विवेचन करने वाले तीनों ही पत्रों का विषय यहाँ संपन्न हुआ। अब जिन्हें प्रथम क्रम में होना चाहिए था, श्री रामानुजाचार्य जी निरूपित जो भक्ति है उसका विवेचन हम श्रवण करेंगे। महाप्रभु श्री वल्लभाचार्य जी ने रामानुजाचार्य जी को वृद्ध वैष्णव कहा है, इसलिए हम सब कनिष्ठ होकर अपने ज्येष्ठ का श्रवण करना चाहते हैं। सो डॉक्टर A.S. अरविंदन जी हमारे साथ हैं, जो श्री लाल बहादुर शास्त्री यूनिवर्सिटी में दर्शन विभाग में प्रोफेसर एवं डीन के पद पर नियुक्त हैं। मैं आपको आमंत्रित करती हूँ। आप चाहे तो संस्कृत, हिंदी, इंग्लिश, जिस भाषा में भी आप प्रस्तुत करना चाहें, यू कैन गो विद दैट। ओम आनंदो ब्रह्मे दिव्यजानात् आनंदाद्येव कल्विमानि भूतानि जायन्ते आनंदेन जातानि जीवन्ति आनंदं प्रयन्त्यभिशं विशन्तीति सैषा भार्गवीवारुणी विद्या परमे व्योमन् प्रतिष्ठिता स य एवं वेद प्रतिष्ठति अन्नवानन्नादो भवति महान् भवति प्रजया पशुभिर्ब्रह्मवर्चसेन महान् कीर्त्या वन्दे तं यमिनां धुरन्तरमहं मानान्धकारद्रुहा पन्थानं परिपन्थिनां निजदृशारुन्धानमिन्दानय दत्तं येन दया सुधाम्बुनिधिना पीत्वा विशुद्धं पयः कालेन करिशैलकृष्णजलधः काङ्क्षाधिकं वर्षति लक्ष्मीनाथसमारम्भां नाथयामुनमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। नमः सभायै अत्र विद्यमानान् सर्वान् विद्वत्तल्लजान् यथायथं प्रणम्य उपस्थितान् अन्यान् सर्वान् वेदोक्त आशीर्वचांसि प्रदाय सर्वेषां कृते अत्र श्री वल्लभाचार्य संप्रदाय आचार्यैः प्रवर्तितायाम् अस्यां सभायां विषयः अस्ति भक्तिः। रामानुजाचार्याणां रामानुजाचार्यमतानुसारेण भक्तेः स्वरूपं किं, कथं रामानुजाचार्याः तत्पूर्वजैः आचार्यैः उक्त भक्तिस्वरूपं प्रतिपादितवन्तः सप्रमाणम् इत्यादि विषये वस्तुतः मया आदौ एताः पृष्टाः कस्यां भाषायां पत्रं प्रेषणीयमिति। यः कामपि भाषां सम्यक् न जानाति सः आङ्ग्लभाषां स्वीकरोति। तत्र कारणद्वयमस्ति। एकं कारणं श्रोतारः कथं शृण्वन्ति अवगच्छन्ति वा इति विषयः एकं कारणम्। अन्यः भाषा तथा अस्ति यस्य कस्यापि शब्दस्य यङ्कमपि अर्थम् अस्माभिः वक्तुं शक्यते। तादृशी भाषा अस्ति। तत्र अस्माकं बाहुल्येन बहुभिः अनुष्ठीयते, आचर्यते, निर्बध्यते च। आङ्ग्लभाषामाध्यमेन सर्वत्र भवतु। यत्र यः आङ्ग्लभाषां न जानाति स विद्वान् एव न। एवं किल अस्माकं सम्प्रदायः आधुनिककाले सञ्जातः। अतः यद्यपि मयि विद्वत्तं नास्ति तथापि अहमपि किञ्चित् विद्वान्, कश्चन विद्वान् इति प्रकटीकर्तुम् आङ्ग्लभाषायां कदाचित् मया प्रयत्नः विहितः। तत्रापि कारणं वस्तुतः भक्तिरेव। भाषायां भक्तिर्नास्ति, वस्तुतः तत्र विषयभक्ति। आचार्य यतोहि तत्र कैश्चित् तत्र पृष्टं
तदा एवम् उच्यते चेत् तर्हि अवाप्तसमस्तकामत्वं कथं भगवतः इति श्रीनिधिमहोदयेन पृष्टं। वस्तुतः तदुक्त्वा अहं मदीयं तत्र पत्रं भवन्तः पठन्तु, तदेव मया यल्लिखितं तदेव उपन्यासः मया चिन्तितम् अत्र रिसर्च् पेपर् इति। अत्र आगत्य यदि तत्र यदि दृष्टं मया सर्वे अत्र भक्तिमन्तः भागवताः दृश्यन्ते, आङ्ग्लभाषायाम् इतस्ततः वदति चेत् कैश्चित् तत्र इतः निर्गत्य बहिर्गम्यते। अतः तावत् तत्र अवाप्तसमस्तकामत्वं भगवतः वस्तुतः तत्तु स्वभावसिद्धं, परन्तु अत्र येभिः यत् प्रकटीकृतं तत्र अयम् अस्माभिः ज्ञेयः विषयः अस्ति। भगवान् शास्त्रोक्तं विहितं कर्म अयम् अनुतिष्ठति, निषिद्धं कर्म नानुतिष्ठति इति प्रीतिम् अनुभवति, तदेव अन्यत् किमपि नास्ति। यतोहि भगवतः अपि तस्मात् शास्त्रं प्रमाणन्ते कार्याकार्यव्यवस्थितौ ये तु शास्त्रम् उल्लङ्घ्य तिष्ठन्ति कामचारतः इत्यादि इत्यादि वाक्य अवलोकन अवसरे अस्माभिः एतदपि अस्माभिः अवगन्तुं शक्यते। भगवतः अनेन प्रीतिर्वा अनेन सन्तुष्टिर्वा न जायते। अस्माभिः सङ्कल्पः कथं क्रियते? भगवान् स्वस्मै स्वप्रीतये स्वयमेव कारयति। इदं कर्म जीवमुखेन स्वप्रीतये स्वयमेव कारयति। कीदृशं कर्म? विहितं कर्म। विहितं कर्म यदि अस्माभिः अनुष्ठीयते सैव भक्तिः, निषिद्धं कर्म नानुष्ठीयते सापि भक्तिः इत्यत्र इनाक्षन् इस् आल्सो एन् आक्षन्। यत् कर्म न कर्तव्यम् इत्युच्यते तत्कर्म अस्माभिः न क्रियते चेत् तदेव वस्तुतः श्रेष्ठं कर्म। यतोहि अस्माभिः असकृत् वार्तालापं क्रियते, सैलेण्ट् रूपेण न स्थीयते। यः सैलेण्ट् रूपेण तिष्ठति सः सैलेन्स् अनुतिष्ठति इति व्यवहारः भवति वा न वा? तत्रापि कर्म भवति वा न वा? सः तूष्णीं तिष्ठति इति तावत् तत्र अर्थात् सैलेन्स् इस् अ ग्रेट् वाट् यु काल् दट् वर्च्यू धर्म। अतः तादृशरूपेण अस्माभिः ज्ञेयं। यतोहि तत्र भक्तिविषये रामानुजाचार्यैः बहु उक्तं। अत एव आचार्यवान् पुरुषो वेद आचार्यैः उक्तम्। आचार्यः इत्युक्ते येभिः अपि पृष्टं वल्लभाचार्याः अधुना न सन्ति, तेषामेव अनुग्रहः अस्ति चेत् इमे जीवाः कुत्र गच्छन्ति इत्युक्ते तत् परम्परागतः। अत एव आचार्यः कः भवितुमर्हति इत्यत्रापि आचार्यैः अनुगृहीतः कश्चन महान् श्लोकः अस्ति। 14 लक्षणानि आचार्ये भवन्ति चेत् स एव आचार्यः। 14 लक्षणानि मया कथ्यन्ते, तत्र यत्किमपि एकं लक्षणमस्ति चेत् सः आचार्यः भवितुमर्हति। परन्तु इति केन आचार्येण अयं श्लोकः अस्माकं कृते अनुगृहीतः इत्युक्ते यः एतादृश 14 लक्षणयुक्तवान् आचार्यः आसीत् तेनैव अनुगृहीतः। किं तत् इत्युक्ते तत्र आचार्यैः श्रीनिवान्तमहादेशिकैः आचार्यलक्षणं, शिष्यलक्षणम्, आचार्यः कथम् अस्माभिः ज्ञेयः इत्यादि विषये तत्र सर्वत्र भक्तिः। तत्र आचार्य भक्तिः इत्युक्ते अतएव भक्तिकोटौ आदौ आगच्छति भरतः। अतएव भरताय परं नमोस्तु तस्मै प्रथमोदाहरणाय भक्तिभाजाम् यदुपज्ञमशेषत पृथिव्यां प्रतितो राघवपादुका प्रभावः। भरतस्य तावत् पादुकाराधनं नाभविष्यति चेत् पादुकयोः प्रभावः राघवस्य च प्रभावः नाभविष्यत् इति किल अस्माकं सम्प्रदायः। अतः आचार्यवान् पुरुषो वेद, आचार्याद्वै प्राप्तं विद्या साधिष्ठं प्रापत् इत्यादि वचनैः आचार्य अनुगृहीता या भक्तिः, आचार्यमुखात् या आगता भक्तिः सैव भक्तिः। एवमेव मम तावत् मम पत्नीसन्निधौ महती भक्तिरस्ति इत्युक्ते सापि भक्तिरेव, परन्तु तद्भक्तिः भक्तित्वेन अस्माभिः व्यवह्रियते वा? पुत्रे भक्तिः, अचेतने भक्तिः, पृथिव्यां भूमिखण्डे भक्तिः, कार्याने भक्तिः, सर्वत्र भक्तिः। एतादृशभक्तयः अत्र आचार्यैः नानुगृहीतः।
भक्तिरित्युक्ते परे ब्रह्मणि भक्तिः अन्यत्र सर्वत्र विरक्तिः यत्र भवति सैव भक्तिः इति अस्माकं सम्प्रदायः। इयञ्च भक्तिः कथम् अस्माभिः ज्ञेया इत्युक्ते आचार्य अनुग्रहेणैव आचार्य दिव्यचरणारविन्द तत्र चरणारविन्दयोः सेवाकरणानन्तरं या अस्माकं कृते मिलति सैव भक्तिः इत्युच्यते। अत एव आचार्यः कः भवितुमर्हति? अत एव आचार्यवत्तया मुक्तौ तस्माद् आचार्यवान् भवेत्। पापिष्टः क्षत्रबन्धुश्च कश्चन श्लोकः तत्र रहस्यग्रन्थेषु नीतः स्वीकृतः। पापिष्टः क्षत्रबन्धुश्च पुण्डरीकश्च पुण्यकृत् आचार्यवत्तया मुक्तौ तस्माद् आचार्यवान् भवेत् इति आचार्यवत्वं यदस्ति तद् अत्यन्तम् आवश्यकम्। आचार्येण अथवा गुरुणा विना या कापि विद्या तत्र आन्लैन् माध्यमेन अथवा यूट्यूब् माध्यमेन अस्माभिः गृह्यते एतत् सर्वं ग्रहणीयम्। एतत् सर्वं यूट्यूब् माध्यमेन न ग्राह्यम् इत्युक्तम् आचार्याणां भाषणमपि न शृणोमि इति कृपया मा वदन्तु। अन्ये विषयाः एवमेव एतत्तु आचार्यमुखादि एकवारम् अस्माभिः श्रुतस्यैव पुनः मननं कर्तव्यम् इति किल अस्माकं श्रुतिमाता अस्माकं कृते उपदिशति। एवम् अस्माभिः आचार्यः कः भवितुमर्हति इत्युक्ते सिद्धं सत्सम्प्रदाये स्थिरधियम् अनघं श्रोत्रियं ब्रह्मनिष्ठं सत्त्वस्थं सत्यवाचं समयनियतया साधुवृत्त्या समेतं डम्बासूयादिमुक्तं जितविषयगणं दीर्घबन्धुं दयालुं स्खालित्ये शासितारं स्वपरहितपरं देशिकं भूष्णुरीप्सेत्। भूष्णुः यहाँ वर्धिष्णुः, a person who wants the upliftment has to approach this type of acharya to get rid of from this terrestrial world. भूष्णुः ईप्सेत्। तत्र तु मम वस्तुतः जिज्ञासा आसीत् न न जिज्ञासा अस्ति इदानीमपि। तत्र यादृशी भावना तैः निरूपिता तादृश्या भावनया यदि भक्तिं कुर्मः तर्हि शास्त्रार्थविरुद्धः भवति खलु इति तथा च तादृशी भक्तिः भवेत् वा न वा इत्यत्र जिज्ञासा नास्ति। आदिमस्तरे भवितुमर्हति। यदि अहं न भोगं नैवेद्यं करोमि चेत् परमात्मा नाश्नाति इति यदि रोदनं करोति काचन बाला अस्तु नाम तत्र अस्ति। परन्तु यदि तत्र प्रवर्धमाना यदि भक्तिर्भवति अन्ततो गत्वा शास्त्रार्थ ज्ञानेन परिपक्वता भक्ति या वर्तते तत्र तु इयं जिज्ञासा भवेत्। यदि अहं नैवेद्यं न करोमि तर्हि नैवेद्यरहितेन अन्ये अन्नभोजनेन मम अत्र संसारे बन्धः भवति। त्वयोपभुक्तसर्गन्धवासोऽलङ्कारचर्चिताः त्वद्भुक्तभोगिनो दासा तव मायां। अतः मायानिवारकत्वेन अथवा अज्ञाननिवारकत्वेन एतन्नैवेद्यं उपयोगं करोति अस्माकम् अथवा उपयुक्ति न तु तस्य कृते किमपि एतेन कार्यम् इति खलु अन्तिम श्रेष्ठा भावना भवेत् इति जिज्ञासा आसीत्। शास्त्र विरोधः इति वक्तुं नैव शक्यते। यतोहि आचार्यैः एतादृशस्थलेषु एतेपि आचार्याणामेव उद्धरणं कृतं किल। तत्र कथं समन्वयः कर्तव्यः इत्येव अस्माभिः तत्रैव जिज्ञासा तदेव इत्युक्ते अहं नैवेद्यं करोमि चेत् भगवान् सन्तुष्टः भवेत् इति भवतः प्रीतिर्भवति किल। अहम नैवेद्यम करोमि भोग लगा देंगे तो भगवान को कुछ होगा। हाय से आपको कुछ हो रहा है ना, वही है। यदि नहीं करेंगे तो भगवान कुछ नहीं होगा, वो आप सोच वो गलत है। भगवान संतुष्ट करेंगे, संतुष्ट भवति तत्र विरोधः नास्ति। सः बुभुक्षितः भवति इति चिन्तनम् अस्ति चेदेव खलु विरोधः। तत्र बुभुक्ष सम्प्रदाये उक्तं, सः तमिळ् भाषायाम् अस्ति उलगमुण्ड पेरुवाय इत्युक्ते जगति ही तस्य भोग है। उलगमुण्ड पेरुवाय यदि आप नहीं देंगे तो उलगम मतलब जगत, उसका वो भोग। यस्य च ब्रह्मचक्षत्रं च उभय भवति। इसलिए आप नहीं करेंगे तो ये तो कर रहे हैं, वो नहीं कर रहे हैं, इसलिए वो बुभुक्षित हो सकता है। हमारे यहाँ है ऐसा है। इसीलिए आचार्य कहते हैं एवं वचनानि
एवं वचनानि पाषण्डेनामपि भवितुम् अर्हति या तस्मात् आचार्य वदन्ति विरुद्धकरणं नास्ति प्रक्रिया न विरुध्यते कल्पितेरेव बाधस्याद् अवोचाम प्रमाणताम्। क्योंकि भक्तभावानुसारेण यदा भगवान स्वरूपं गृह्णाति तो यशोदाया स्तन्यं विना बुभुक्षितोऽपि भवति। भक्तभावानुसार यद अनुग्रहं भावानुसारेण तत् सदनुग्रहं सच्च असो अनुग्रहं न तो लोकविधया न तो वेदविधया। अणुमपि वेदविरुद्धं पाषण्डम् आचार्ये उक्तं विरुद्धकरणं नास्ति प्रक्रिया न विरुध्यते परंतु कश्चित् भगवत क्यों तस्मादेव उक्तं यथा कथंचित् महात्म्यं तस्य सर्वत्र वर्ण्यते। वेदापि शास्त्रा अपि वदन्ति ते यथा कथंचित् महाराजस्य चलितुं सामर्थ्यमिव। वेदापि वदन्ति नेति नेति यद् भगवतः सामर्थ्यं भक्तभावानुसारेण स्वरूपं गृह्णोति यदा भक्तं अतः सख्य भक्ति अप्रेरित प्रिय कर्तृत्वं तत्र मा चिन्तयन्तु अन्यथा मा चिन्तयन्तु। यदि केवलं किम् अस्ति वस्तुतः कथं तत्र समन्वयः कृतः इति विषयं ज्ञातुमेव यदि तत्र कथं वा तत्र सपर्यगा शुक्रमकायमवर्णम् अस्नाविरं शुद्धम् अपापविद्धम् इत्यादि कविर्मनीषी परिभू स्वयंभू इत्यादि वर्तते। तत्र बुभुक्षा इति गुणः तत्र आरोप्यते वा अथवा वस्तुतः अस्ति वा? तत्र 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 अहं किञ्चित् निवेदयामि। तत्र कस्मै देवाय हविषा विधेम इति वेदेषु अस्ति। परं भगवती परमात्मनि बुभुक्षा अस्ति न वा इत्ययं प्रश्नः वर्तते। तस्मिन् परब्रह्मणि अस्तु यदा भक्तः नैवेद्यं करोति समर्पयति भगवते तदा स चिन्तयति यत् मदीय अर्पितेन अनेन नैवेद्येन तस्य यदि तस्मिन् सुखं जायते तस्मिन् भगवति इति मदीया तत्र सुखं जायते इति वक्तुं शक्यते। स तु आनन्द एव अस्ति। तत्र विशिष्टाद्वैतसिद्धान्ते किमस्ति स ईश्वरः स च चिदचिदविशिष्टः भगवान् श्रीमन्नारायणः स पररूपेण श्रीमती वैकुण्ठे तिष्ठति। तत्र परव्यूह विभव अंतर्यामी अर्चावतार रूपेण ईश्वरः पंचधा। तर्हि यस्मै नैवेद्यं निवेद्यते अस्माभिः तत् परव्यूह विभव अंतर्यामी ईश्वरः नास्ति। स तु अर्चावतार रूपेण अस्माकं गृहे विराजमानः अस्ति स ईश्वरः। अस्तु स अर्चावतार रूपेण ईश्वरः भगवतधीनः भक्ताधीनः वर्तते। अस्तु तस्य अभेदः वर्तते खलु? हाँ तो वर्तते एव परम अर्चावतार रूपेण श्रीरंगे अयोध्यायां मथुरायां भगवतः ये विग्रहाः सन्ति ते अर्चावतार रूपेण विराजमानाः सन्ति। स्नानं नैवेद्यं चन्दनं तत् सर्व अतः नैवेद्यार्पणेन अर्चावतार रूपेण ब्रह्मणः तत्र सुखकरं स्यात् इदं नैवेद्यं। श्रीनिधेः आकांक्षा न शान्ता तत्र परब्रह्म विभव भगवतः बुभुक्षा भवति। तो अर्चावतार रूप में जो भगवान श्रीनाथ जी में श्रीरंगम में अयोध्या में विराजमान है इन भगवान को नहलाऊंगा तो इनको प्रसन्नता होगी, इनको चंदन लगाऊंगा तो प्रसन्नता। यदि अदभिन्नाभिन्नं तत्तदभिन्नं करो। यदि अर्चावतार की कल्पना वैष्णव नहीं करेंगे तब तो हम भी शंकरवत निर्गुणी हो। न तथा नास्ति अर्चावतारेषु तो कर्तव्यमेव स्नानादिकं तत्तु वेदविहितमेव होगा ना। वो हमारे रामानंद संप्रदाय में बिल्कुल ठीक है कि भगवान को भूख लग रही है भाई भंडारा ऐसा बनाओ कि राम जी पाएंगे तो प्रसन्न होंगे तो हम उसको नहीं तत्समीचीनं तद्भिन्नाभिन्नं भिन्नमे अभिन्नमेव इत्यत्र न कापि संशीतिः। परन्तु यतैः यदुक्तम् अर्चारूपेण यदा अस्माभिः भगवतः आराधनं क्रियते अर्चारूपी भगवान् श्रीमूर्तिः कथम् आराध्यः इति कश्चन क्रमः अस्माभिः परिपाल्यते। स्मार्तक्रमः अत्र आगमक्रमे अधुना तावत् भगवतः भोजनकाला सञ्जाता अतः भगवते भोजनं निवेद्यं नो चेत् भगवतः बुभुक्षा भवति इति जीवः चिन्तयति। तस्य बुभुक्षा अस्ति वा इति सैव जानीयात्।
डॉक्टर पांडुरंग वामन काणे ने धर्मशास्त्र के इतिहास में इसी बात को उठाया है भक्ति पे लिखते हुए, और उन्होंने लिखा है कि शबरी को पता था कि ये तो परिपूर्ण परमात्मा श्री राम, लेकिन वो दंत से, जैसे इंद्र ने ऋग्वेद में वो दांत से काटे हुए सोम को भी पी लिया और वो इंद्र का सखा भाव ऋग्वेद में प्राप्त हो गया, बिल्कुल वैसे ही शबरी के दांत वाला श्री राम खा गए और वो मित्रों के साथ, गोपों के साथ श्री कृष्ण खा गए। तो उनकी जो ये भावना है कि इनको सुख प्राप्त हो रहा है शबरी के खिलाने से, वही वाला बाल, वो तो परिपूर्ण, उनको क्या, उनको भोग लगेगा। So upfront, this proposition of only Bhakti Yoga directed towards Narayana as being the cause of moksha faces multiple challenges. These objections are explained as follows. First of all, the ultimate pramana or authority for understanding the path to moksha is Veda. Where does the Veda speak of Bhakti? Indeed, the word Bhakti already appears in the Veda. We can recall one instance of the mention of Bhakti in the Shvetashvatara Upanishad as follows. Yasya deve, I already quoted this. Yasya deve para bhaktihi yata deve tata gurau tasyaite katita hyartaha prakashante mahatmanaha akatitaha pyarta. Yes, a person who has bhakti in deva as well as in yes no akatitaha pyartaha यतोहि इन्होंने सही बोला है। यतोहि हम क्या हमेशा सोचते हैं, हमारा भी गुरु है, गुरु ने जो उपदेश दिया है, गुरु ने जो पढ़ाया है, वो वही हम पढ़ाते हैं हमारा शिष्यों का। कभी भी गुरु ने कुछ नहीं पढ़ाया होगा, वो हमारा बुद्धि में आ गया होगा, उस समय हमको क्या करना, क्या सोचना चाहिए, ये गुरु अनुग्रह से हमको आ गया है। नहीं, हम गुरु जी को भी ये पता नहीं था, मुझे आया है, ये नहीं सोचना चाहिए। हाँ, कंठता गुरु अनुग्रहेण कंठता अनुक्ताः, परन्तु केचन विषयाः एवं सन्ति, छात्रः अत्यन्त बुद्धिमान् अस्ति, स्वयं जानीयात् किमर्थं कालक्षेपः कर्तव्यः इति धियापि गुरुभिः एवं तत्र उक्तं स्यात्, एवं त्यक्तं स्यात्, परंतु ये नहीं सोचना चाहिए आप जाकर पूछ लीजिए हमारा गुरु जी को, अभी भी वो नहीं बता सकते। ये क्या बात है यार, गुरु तो गुरु होता है। हाँ, लब्ध विद्या गुरुम द्वेष्टि इति। अतः वो अभिप्राय यहाँ नहीं। अकथिताः अपि अर्थाः यस्य भक्तिः गुरौ देवे च अस्ति तस्य भवति इति अनेन तावत् सूचितं, तद् वस्तुतः समीचीनम्। अकथिताः अपि अर्थाः प्रकाशन्ते। Therefore, it is not frequently referred to as the means of moksha in the body of the Vedas. Secondly, when the Vedas speak regarding the path to moksha, it is actually stated that jnana alone is the cause of moksha. As is noted, tamevam viditva adimrityumeti nanyah pantayanaya vidyate. That means, by knowing him alone, one can attain immortality. There is no other path than this. And again, in the Purusha Sukta, tamevam vidvan amrita iha bhavati nanyah panta vidyate ayanaya. By knowing him alone, one can attain immortality. There is no other path than this. Further, yayenam viduhu amritaste bhavanti. Taittiriya Narayana Upanishad. The one who knows becomes immortal. Brahma vidapnodi param. The knower of the Brahman attained the supreme. Brahma veda brahmaiva bhavati. Mundaka Upanishad. The knower of Brahman becomes Brahman. And such other statements, multiple authoritative Vedic statements thus indicate jnana to be the cause of moksha. Keeping all these statements in mind, even Sri Adi Shankara Acharya states in the beginning of his Gita Bhashya as follows: Tasyasya Gita Shastrasya Sankshepataha Prayojanam Param Nishreyasam Saketukasya Samsarasya Atyantoparama Lakshanam Tacha Sarvakarma Sanyasa Purvakat Atmajnana Nishta Rupat Dharmat Bhavati Dharmat Eva Bhavati iti Teshamipi Acharyanam. Kimartham I quoted Sri Shankaracharya means, of course, Vidwan knows. Shankaracharya himself is also accepting this type of concept. In short, the ultimate purpose of the Gita is to set forth the nature of the highest good, that is called moksha, which consists of complete cessation of the cycle of samsara. Samsara को बंद करने के लिए यही एक रास्ता है.
This is brought out by being resolute in the knowledge of the self, which is preceded by the renunciation of all works. Further, there are also Vedic texts which speak of upasana as a means to attain moksha. Say atmanameva lokam upasita, etc., etc. From these, it can be understood that upasana rupena vedana, knowledge in the form of meditation, is what is declared to be the cause of moksha. The third one, the idea that bhakti alone causes moksha is also contrary to the view of the Shruti, which propounds in several places that karma samuchaya, that is, the combination of karma, performance of works, and knowledge is necessary for moksha. For example, in the Isha Vasyopanishad, it is stated vidyam cha avidyam cha yastado bhayam saha avidyaya mrityum tirtva vidyaya amritamashnute. One who knows that both karma, that is avidya, and jnana vidya are one. By karma avidya one crosses over death, and by jnana vidya one becomes immortal. The fourth one, there are several passages in the scripture which indicate that moksha is obtained only by the will of Bhagavan and by nothing else. Chadurvida bhajante mam janaha sugurdinorjana jnani tu atmaiva me matam iti katayanti. Tesham jnanayukta Chadurvida bhajante mam janaha sugurdinorjana arto jignasu rattati jnani cha paradarshava तेषां ज्ञानी नित्ययुक्तः एकभक्तिर्विशिष्यते प्रयोगिज्ञानिनोत्यर्थम् अहं स च मम प्रियः उदाराः सर्व एवैते ज्ञानी तु आत्मैव मे मतम् आस्तितस्य युक्तात्मा मामेवानुत्तमां गतिं बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति समहात्मा सुदुर्लभः इति भक्तिविशिष्टज्ञानस्यैव तत्रापि भक्तिविशिष्टज्ञानस्यैव तत्र आचार्यैः तत्र रामानुजाचार्यैः तत्र प्रपञ्चितम् अतएव नायमात्मा प्रवचनेन लभ्यः न मेधया न बहुनाश्रुतेन यमे वैषवृणुते तेन लभ्यः तस्यैव आत्मा विवृणुते तनुं स्वाम्. The self cannot be attained by instruction, nor by intelligence, nor by hearing about it many times. Rather, he was explaining the same thing. Sometimes when we are doing the Shastrastha Vichara, nothing to be attained. Only the Kalakshepa is going on, that's all. We will show that our intelligence, I know better than you, I know better than you. Parantu when the bhakti is taking place, all are equal. So that is why about Shastrastha, the bhakti is more than the greater than the Shastrastha. Of course, Shastrastha is also must. Srinidhi तुरंत पूछेंगे गुरुजी आप क्यों ऐसा बोल रहे हैं, ये तो भक्ति का सभा गुरुजी, इसलिए भक्ति के बारे में बोलना हमारा औचित्य रहेगा. इसलिए भक्ति इज मोर देन दैट इज वाई रामानुजाचार्य मेड एन अन्वय भक्ति विशिष्ट ज्ञानमेव मोक्ष साधनम इति he says yes नायमात्मा प्रवचनेन लभ्यः न मेधया न बहुना श्रुतेन यमेवैष वृणुते तेन लभ्यः तस्यैव आत्मा वृणुते तनुं. The self cannot be attained by instruction, nor by intelligence, nor by hearing about it many times. Rather, he whom the self chooses, by him alone he can be attained. And to him the self reveals his forms. That is the Mundaka passage says. From these kinds of passages, it becomes clear that the attainment of the self is under the control of the will of the Bhagavan. Yadi Bhagavan ichchati chedeva asya tavad gatir bhavati iti. There is no indication in Veda that upasana or meditation or Narayana alone leads to moksha. There are passages in Veda which reveal that meditation upon gods like Indra and Shiva can also lead to moksha. For example, in the Pradardhana Vidya, there is a Vidya called Pradardhana. Vidya of the Kaushitiki Upanishad, Pradardhana is taught that meditation upon Indra leads to the attainment of moksha. Similarly, in the Atharva Shirsha Upanishad, it is revealed that meditation upon Rudra leads to moksha. From such other example, it becomes clear that upasana or meditation on the specific deity is not necessary for moksha. Narayanaha eva moksham pradatum shaknoti iti tavad etat contradiction bhavati. Shivasyavi eva moksha pradaditvam Indrasyavi eva moksha pradaditvam ityasti kila tatra samadhanam vadati acharyaha. All these objections are systematically refuted by Sri Ramanuja in the Sri Bhashya and the Gita Bhashya.
at the commencement of his Bhashya for the middle Madhya Shatke of the Bhagavad Gita, Sri Ramanuja clarifies his position regarding the nature of bhakti. Therefore, Acharya Ramanuja makes 4 affirmative propositions regarding the concept of bhakti. In the Tika called Tatparya Chandrika of Swami Vedanta Deshika reveals these 4 assertions as follows. Upasanameva natu jnanamatram ityeka pratigna. Upasanameva natu jnanam. Iti first pratigna. Jnana itself is not the cause of moksha, it is attainable through upasana. Even tatrabi bhakti rupapannam nopasana matram iti ditiya. Upasana is also not the cause of moksha unless it is of the nature of bhakti. Evam vidam upasanameva natu karma samuchitamiti tritiya. Karma is an only an aid of accessory for performance of upasana. Tacha paravishayameveti chaturthi. Upasana should be directed towards highest Brahman alone for obtaining moksha. So therefore, how does Sri Ramanuja reconcile all these aspects of bhakti while making these 4 affirmative propositions? First, Sri Ramanuja agrees that jnana or knowledge is necessary for attainment of moksha. ये आचार्यों का ये स्वभाव है, जो भी गलत बोलते हैं ना उसके पहले स्वीकार करते हैं, यस बट यस स्वीकार कर देंगे तो अपोजिट वाले कुछ तो होगा ना. इसे आचार्य नाम अयम स्वभाव सर्वत्र भवन्तः पश्यन्तु. नूनं नूनमपि कुत्रचित् वदन्ति, नूनमित्य अर्धाङ्गीकारे, एवं न सत्यमित्य अर्धाङ्गीकारे स्वीकृत्य तदनन्तरम् एवम् अवगच्छतु इति बोधयति. तद्वदेव अत्र आचार्याः अपि तत्र रामानुज agrees that the jnana or knowledge is necessary for attainment of moksha. The Vedic statements which declare the aspect of jnana or vedana find resonance with those statements that then go to declare the aspect of dhyana or upasana meditation. For example, having stated tamevam vidwan amrita iha bhavati nanyah pantha vidyate yanaya, by knowing him alone one can attain immortality, there is no other path than this. The Shruti text then go on to declare Atma vare drashtavya shrotavyo mantavyo nididhyasitavyaha maitreyi atmano vare darshanena shravanena matya vijnanena idam sarvam viditam. Maitreyi, the self should be realized, should be heard of, reflected upon, the meditated upon. By the realization of the self through hearing, reflection and meditation, all these becomes known. This is the Brihadaranya Upanishad. The connection between jnana and upasana is further clarified by Sri Ramanuja as follows. Smriti santana rupam darshana samanakaram dhyanopasana shabda vachyam ityavagamyate. Katam paschantu. Smriti santana rupam darshana samanakaram dhyanopasana shabda vachyam. Dhyana shabdena upasana shabdena yo artha labhyate saupi iti avagamyate. From this, it becomes evident that jnana or vedana in the form of succession of memories has the same character of direct perception, and this is what is exposed as dhyana or upasana, that is called meditation. Yes, I will have. Yes, you will have, okay, not now. Acharya Sri Ramanuja further goes on to say, Upasanantu bhakti rupapannameva paramapraptyupaya bhutamiti vedanta vakya siddham. Upasanantu bhakti rupapannameva paramapraptyupaya bhutam iti vedanta vakya siddham. It is established in the Vedanta text that only upasana, which has taken the form of loving devotion, that is called bhakti, becomes the means for attainment of the supreme, that is called moksha. Indeed, Linga Purana declares the same explicitly, Snegapurvakam anudhyanam bhaktirityabhidiyate. Repeated remembrance coupled with love is what is termed as bhakti. From all these statements, it becomes evident that jnana or vedana in the form of succession of memories has the same character of direct perception, and this is what is expressed as dhyana or upasana. And when such dhyana or upasana is coupled with love, it becomes called bhakti. When such bhakti is directed toward the Supreme Brahman, then it becomes the cause of moksha.
The words jnana or vedana, dhyana, upasana are synonyms, paryaya shabda, with bhakti, and are merely indicating different aspects of bhakti. Therefore, bhakti alone is the cause of moksha. This is the position of Sri Ramanuja on bhakti. How is all this reconciled with the statements of the Veda that indicate moksha as being granted only by the choice of Bhagavan? There is no difficulty with reconciling this. Ramanuja says, the fact that bhakti alone is the cause of moksha is non-contradictory to Vedic passages which state, Yame vaisha vrunute tena labhyaha tasyaisha atma vrunute tanum swam. He whom the self chooses, by him alone he can be attained, and to him the self reveals his form. This is what he says. This is because of the term upasana denotes continuous remembrance of the Supreme Person, and such a remembrance itself becomes the cause for one to become chosen by the self. Bhakti is therefore explained as varaniyata hetu, the cause of becoming the chosen. Therefore, there is nothing contradictory in saying that bhakti or upasana is the cause of moksha, and at the same time, moksha is bestowed in accordance with the choice of Bhagavan. Bhakti becomes the reason for becoming chosen for deliverance. Indeed, Sri Krishna has also spoken of the same in Gita, as in Tesham satata yuktanam bhajatam priti purvakam dadami buddhiyogam tam yena mam upayanti te. It is for this reason that bhakti can also be defined as follows. Bhaktirapi niratijaya priya ananya prayojana sakala itara vaitrishnavaha jnana vishesha eva. Bhakti, moreover, is a special type of knowledge which takes the form of supreme love for Bhagavan, and at the same time leads to the development of aversion to all things other than Bhagavan. By this, the relationship between jnana and bhakti is indicated. Such bhakti in the form of the special type of knowledge, jnana vishesha, become the cause for becoming chosen for deliverance. The next problem to solve is regarding the necessity of karma for moksha as revealed in verse avidyaya mrityum tirtva vidyaya mritamashnute. Sri Ramanuja, Acharya Ramanuja indicates atra avidya shabdena vidyetaratvad varnashramacharadi purvoktam karma uchyate. Atra avidya shabdena vidyetaratvad varnashrama acharadi purvoktam karma uchyate. Sorry, atra avidya shabdena. Atra vidya shabdena cha bhakti rupapannam dhyanam uchyate. Here, the word avidya refers to what is not vidya, that is duties pertaining to one's varna and ashrama. On the other hand, the term vidya refers to the meditation that has transformed to the state of bhakti, loving devotion. Therefore, according to Sri Ramanuja, karma being a necessary of bhakti becomes clear from this passage. There is also reference to the same thing in Gita, yatah pravritti bhutanam yena sarvam idam tatam swakarmana tamabhyarcha siddhim vindati manavaha. And again in the Vishnu Purana also, varnashramacharvata purushena parapumanu vishnur aradyade panta nanyaha tat toshakarakaha. Finally, regarding the issue of the appropriate object of devotion, Sri Ramanuja quotes in his works numerous scriptural authoritative statements to show that upasana should be directed towards highest Brahma alone for obtaining moksha. In the context of the Pratadhana Vidya and the Atharva Shiro Upanishad, etc., it is to be noted that the terms Indra, Shiva, etc., ultimately refer to the Supreme Bhagavan Narayana alone by Sarvashaka Pratyanyaya. Sarvashaka Pratyanyayana Antaryami eva karoti iti asmakam sampradaya. It is concluded by Sri Ramanuja that the Supreme Brahman denoted in the Veda is the personal deity, Sriman Narayana. Therefore, there is no contradiction in the Vedic passages regarding the object of bhakti being the Supreme Brahman, Narayana alone. Further, by the Tatkatunyaya, it is established that moksha is attained only by worshipping the Supreme Brahman, Sriman Narayana. In the Vedartha Sangraha, Sri Ramanuja summarizes this very concept of bhakti succinctly as follows. Yeda duktam bhavati yoyam mumukshuhu vedanta vigida vedana rupadhyanadi nishtaha yada tasya sasminneva anudhyane niravadikadishaya pritir jayate tadaiva tena labhyate parapurushaha iti. This is what is meant. When one who is desirous of moksha becomes established in the form of meditation, that is dhyana, that is in accordance with the knowledge as established in the Vedanta
And further, when that meditation itself comprises of all surpassing love, bhakti, then it becomes the cause of attainment of Supreme Person. By this summary statement, the oneness of the spectrum of jnana, dhyana, bhakti is clearly brought about by Acharya Ramanuja. This is in accordance with what is clearly established in the Gita. Purudasavara partha bhaktya labhyastvananyaya. By undivided bhakti alone can one, O partha, attain me. Bhaktya tvananyaya shakyaha ahamevam vidorjuna. Jnadum drashtum cha tattvena pravettum cha parantapa. By undivided bhakti alone can one know me, O Arjuna. Having known me, one can have a vision of me and enter into me or attain me. Bhaktya mam abhijanati yavan yaschasmi tattvataha tato mam tattvato jnatva vishade tadanantaram. Tadanantarameva praveshaha tatra bhavati. By bhakti alone can one know me truly as to what I am. Having thus known me truly, one enters into me, that is called attains me. Bhakti is therefore a special kind of knowledge which has taken loving form of meditation upon the Supreme Bhagavan. This is what is also indicated by the Vakyakara, Vartikakara Bodhayana as well. Sri Ramanuja's system is therefore also in complete obedience to the views of previous preceptors of the Vedanta, as stated by Sri Ramanuja himself. Bhagavad Bodhayana Tanka Dramida Guhadeva Kabardi Bhanuchi Pravritya Vigita Shitta Parigirgita Puratana Veda Vedanta Vyakyana Suvyaktartha Shuti Nikara Nidarshitoyam Pantha. इतना आचार्य को वहाँ उल्लेख किया है. This is the path led by the Vedas, whose import has been clearly revealed by the ancient commentators of the Veda, Vedanta, and has also been adopted by the great preceptors, beginning with the blessed Bodhayana, Tanka, Dramida, Guhadeva, Kapardin, Bharuchi, and others also. The stages of bhakti in the doctrine of Sri Ramanuja, the steps to moksha. Having established the oneness of the spectrum of jnana, dhyana, bhakti, Sri Ramanuja also delineates three important stages of bhakti or bhakti yoga as being parabhakti, parajnana, paramabhakti. Sri Sudarshana Suri, a great acharya in the lineage of Sri Vaishnava preceptors, defines the three stages of bhakti as follows. Sudarshana Suri is the comment of Sri Bhashya commentary. Shuta Prakashika. Shuta Prakashika is written by Sudarshana Suri. Sakshatkara abhiniveshaha parabhaktihi. Sakshatkara abhiniveshaha parabhaktihi. The intentness of determination to attain the vision of Bhagavan is what is called as parabhakti, the higher devotion. This leads to the next stage. Sakshatkaraha parajnanam. The attainment of the vision of Bhagavan is what is called as parajnanam. This leads to the next stage. Paschad anubhavabhiniveshaha paramabhaktihi. The intentness of determination to continually experience Bhagavan, which follows the vision of Bhagavan, is what is called as paramabhakti, the highest devotion. The same three stages achieved by a bhakta are alluded to in the Smriti text also. For example, Bhaktya tvananyaya shakyoham evam vidorjuna jnadum drashtum cha tattvena praveshtum cha parantava. And again, Bhaktya mam abhijanati yavan yaschasmi tattvataha tato mam tattvato jnatva visheta tadanantaram. For these texts, it becomes clear that jnana, darshana, prapti are the three stages attained through the spectrum of bhakti. This pathway to moksha through the concept of bhakti in the system of Acharya Sri Ramanuja is reconciled as follows. The development of love or attachment to God in its primal stage, Arambe, is simply called bhakti. This elementary state of bhakti is what is defined as Mahaniya Vishaye Preetihi Bhaktihi. The love directed towards a great of illustrious individual, that is Acharya Bhaktihi, Guru Bhaktihi, Pitur Bhaktihi, Matur Bhaktihi, Gyanishu Bhaktihi. By contact with religious minded people and by listening to discourse regarding spiritual matters, this elementary love towards Bhagavan develops in its stage of infancy. This results in an intense desire to know Bhagavan with more clarity. For this, one has to resort to the appropriate study of scriptures to gain an understanding of the nature of the individual self. Atmajnana Sampadanartham.
the nature of Paramatma, nature of the means to attain the Paramatma and etc. This kind of knowledge is called Vakyartha Jnana, the knowledge obtained by comprehending the words of the scripture. This kind of knowledge derived from mere verbal comprehension is insufficient to lead to bhakti. The devotee then pursues the practice of karma yoga, jnana yoga, etc., culminating in what is called bhakti yoga. This bhakti yoga is defined as bhakti rupo yoga chittaikagrata sadhanam upaya bhedaha. At this stage, knowledge of Bhagavan causes a deep intentness or determination to attain the vision of Bhagavan. This yearning to attain the vision of Bhagavan is what is called parabhakti. This stage is what is referred to in the Gita as jnana. By the grace of Bhagavan, this intense yearning results in a momentary experience of Bhagavan. This momentary experience of Bhagavan is called darshana samakara jnanam, a vivid experience of Brahman which is almost similar to the direct perception of Brahman that can be attained only in Sri Vaikuntham. This is vivid experience of the Bhagavan is what is called as parajnana. This stage is what is referred to as darshana samanakara in the Gita. This is momentary visual experience. Darshana creates an extraordinary love for God which heightens the yearning to attain a continuous and permanent experience of Bhagavan. This is what is called as Parama Bhakti. This highest form of bhakti triggers the grace of Bhagavan, and by such grace one attains the realm of Sri Vaikuntham Kshetram, of Vaikuntha Kshetra, to engage in continuous permanent experience of Bhagavan. This is moksha. Parama Bhakti becomes the immediate cause of the ultimate fruit, moksha, which constitutes the attainment of Bhagavan. Therefore, prapti or attainment Bhagavan is called by Parama Bhakti alone. This is brief, is the concept of bhakti in the system of Sri Ramanuja. It is apt to quote the Mangala Shloka of the Sri Bhashya to sum up this doctrine as follows. Akila Bhuvana Janma Stema Bhangadilile Vinata Vividha Bhuta Brada Rakshaiga Dikshe Shruti Shirasi Bibite Brahmani Srinivase Bhavatu Mama Parasmin Shemushi Bhakti Rupa. Here, Shemushi Bhakti Rupa Me Bhavatu Iti Bhagavantam Prarthayati Bhagavan Sri Ramanuja. I would like to conclude my talk by quoting the words of Prahlada, who speaks of 9 different ways of developing bhakti towards Bhagavan. Saptamaskande. Shavanam Kirtanam Vishnoho Smaranam Padasevanam Archanam Vandanam Dasyam Sakyam Atma Nivedanam. Here I wanted to tell one more thing about this Atma Jnana. Why the Acharyas or the Rishis are created the Shastras. There is a very famous sloka in Venkatadhvari, Vishwagunadarsa Champu. Shastram Bhuri Nijaswarupa Mataye. Shastram Bhuri Nijaswarupa Mataye Aradhanartam Vapuhu Swadhyanaya Manascha Buddhi Managam Labdumcha Tirthadigam Tatvanya Pyupadeshtu Uttamagurunu Tatvanu Grinnadinaha Samsare Tatabibramema Yadikim Kurvita Sarveshwaraha Kim Kurvita Sarveshwaraha iti Tavad Tatra Antime Vadati Katanasya Ayam Aviprayah Sarvanyapi Shastrani Kimartam Asmahangrite Acharyihi Atava Rishibhihi Anugrihitani Ityukte only to attain the knowledge. So Shastram Bhuri Nijaswarupa Mataye Atmajnana Sampadhanartameva. Self-realization. To get the self-realization, bhakti is more important than the other sadhana. So, sarve vayam bhakti mandaha bhaveyuhu bhavanti bhavantu iti sampratya avakasam datvadbhyaha sarvebhyaha pauna punyena tadu pranamanjalim vidaya upaharami dhanyavada upasamharami dhanyavada. पृच्छतु भोः अत्यने पृच्छामि यदि अन्येषामपि अस्ति भवन्मुखात् आरभ्यते मैं गुरुजी को पूछ लेता हूँ ददामि बुद्धि योगम ते ददामि बुद्धि योगम तम येन माम उपयान्ति ते भगवान श्री कृष्णः बुद्धि इति शब्दस्य प्रयोगः भगवता कृतः तत्र जयपुरीयेन
परमविदुषा पंडित मधुसूदन ओझा इत्यनेन तत्र गीताभाष्यप्रसङ्गे इदं कथितमासीत् लिखितमासीत् तेन आचार्येण बुद्धिशब्दस्य अर्थः तदा गीतायाः प्रतिपाद्यः विषयः ज्ञानं नास्ति कर्म नास्ति भक्तिरपि नास्ति तत् प्रतिपाद्य भगवता यत् योऽयं विषयः तत्र प्रतिपादितः तद् विषयः अस्ति बुद्धिः भगवान् स्वयमेव बुद्धिशब्दस्य प्रयोगः भगवता कृतः तदा यत् शाङ्करादयः बुद्धिशब्दस्य ज्ञानम् इति अर्थः कुर्वन्ति रामानुजीयाः वैष्णवाः भक्ति इति अर्थं स्वीकुर्वन्ति अन्ये ये केचन ते कर्मार्थं कुर्वन्ति बुद्धि इत्यत्र शब्दस्य यदा अभिधार्थेव बुद्धि इति शब्दस्य ज्ञानं भवति कथं तत्र लक्षणायां भक्त्या सह तत् शब्दः योजनीयः इति मदीया जिज्ञासा वर्तते वस्तुतः आङ्ग्लभाषायामपि कथ्यते व्हाट यू इंटेंड इंटेंशन क्या है वो देखना पड़ेगा भगवान को इंटेंशन किम उद्दिश्य सा तत्र बुद्धिशब्दः प्रयुक्तः आचार्यैः रामानुजाचार्यैः योऽयम् अर्थः उक्तः स एव अर्थः अस्माभिः ग्राह्यः ज्ञानमपि अर्थः तत्र अस्ति बहुभिः आचार्यैः ज्ञानम् इत्यस्मिन् अर्थेपि बुद्धिशब्दस्य तावत् अर्थं स्वीकुर्वन्ति परन्तु वस्तुतः भगवतः यद् अभीष्टं योऽयम् अभीष्टः अर्थः अस्ति सः अर्थः रामानुजाचार्यैः उक्तः भक्तिरेव इति अस्माभिः सदृढं सप्रमाणं वक्तुं शक्यते अत एव मम शेमुषी भक्तिरूपा बुद्धिर्मनीषादिशना दीप्रज्ञा शेमुषी मतिः इति किल पर्यायशब्द तत्र शब्दाः सन्ति तत्र शेमुषी भक्तिरूपा इति उक्तत्वात् आचार्यैः उक्तः यः अर्थः स एव ग्राह्यः नो चेत् भगवान् कृष्णः एव प्रमाणं सः न दृश्यते यदि दृश्यते चेत् वयं पृष्टुं प्रभवामः श्रीनिधिरपि पृष्टुं प्रभवति परन्तु न दृश्यते किल यदा न दृश्यते आचार्याः एव प्रमाणम् एवं किल आचार्य उक्तमेव अस्माकं कृते प्रमाणं भवति अपरः प्रश्नः यत् भवतां यत् शोध आलेखः यत्र आचार्यैः समेषाम् अस्माकं कृते तत्र उपदिष्टाः तत्र पाञ्चरात्रविषये यत् ये सर्वे वैष्णवसम्प्रदायाः सन्ति तेषु सर्वेष्वेव सम्प्रदायेषु श्रीमद् रामानुजाचार्यवर्याणां सम्प्रदाये आचार्याणां सम्प्रदाये तत्र पाञ्चरात्रस्य महिमा स्थापितः भगवता रामानुजाचार्येण श्रीभाष्ये एव परं तेन ते स्वयम् इत्थं न यत्र कुत्रापि नवग्रन्थे ये नवग्रन्थाः सन्ति आचार्याणां कुत्रापि तैः इत्थं न लिखितम् आसीत् यत् अहं पाञ्चरात्रमतानुयायी तर्हि पाञ्चरात्र आगमस्य यथा यामुनाचार्येणापि आगमप्रामाण्यविचारः इति ग्रन्थः लिखितः तत्र वेदेषु पुराणेषु पाञ्चरात्रेषु येषु सर्वेषु ग्रन्थेषु कथं तत्र एकत्वेन सामानाधिकरण्यं तेन विशिष्टाद्वैतसम्प्रदाये उपन्यस्तमस्ति आचार्याः इत्युक्ते तत्र रामानुजाचार्याणां तावत् आगमः किं पाञ्चरात्र आगमः इति स्पष्टं तैः तत्र नोक्तमिति इत्येव किल ते यतोहि कालिदासः आदौ वागर्ताव्यसम्पृक्तौ इति वदति सीम् अहं कालिदासदासः इति काल्याः दासः इति वदति वा तद्वत् स्वयं यदा उक्तवन्तः स्वयं तावत् तस्मिन्नेव आगमे सन्ति इति आचार्यैः अस्माकं कृते उक्तं वयं तु तिलकं धृत्वा अहं वैष्णवः इति किमर्थं वक्तव्यं तद्वदेव यदा आगमस्य प्रामाण्यं सुदृढीकृतं यामुनाचार्येण यद् नित्यग्रन्थेषु तावत् आचार्यैः तावत् पाञ्चरात्र आगमस्य उपासना विदिता तर्हि अत एव स्वयम् आचरते यस्मात् तस्मात् आचार्य उच्यते स्वयम् अनुतिष्ठवन्तः स्युः एवमेव अस्माभिः वक्तव्यम् अतः स्पष्टतया नोच्यते चेत् तत्र तथा बाधः नास्ति इव भाति किं भोः शुरु है तत्र मम तु अयं प्रश्नः नास्ति जयतीर्थ श्रीमच्चरणेरेव उद्घाटितः अयं प्रश्नः न्यायसुधायां तत्र पाठवापन्न ध्यानस्य अपरोक्षकारित्ववादिनां रामानुजीयानां दर्शनस्य मोक्षसाधनत्वप्रतिपादकत्व श्रुतिविरोधः दर्शनस्य ये तु ध्यानमेव परमपाठवापन्नम् अपरोक्षाकारम् इति मन्यन्ते तेषां दर्शनश्रुतयः उपचरितार्थाः प्रसज्यरन् मुख्यतया कथं तत्र भवति आमामां तथैव भवतां दृष्ट्या तद् उपचरितरूपेण भवति भवताम् उपचरिताः अर्थाः प्रसज्यरन् दर्शनश्रुतयः ध्यानं
ध्यानं ये तावत् साधनमिति वदन्ति रामानुजाचार्याः। ध्यानमेव ध्यानं तत्रापि ध्यानं नाम किं परमपाठवापन्नम् अपरोक्षाकारम् इति ध्यानमिति भवन्तः वदन्ति खलु। तत्र दर्शनश्रुतयः तर्हि उपचरितार्थः प्रसज्येरन् दर्शनश्रुतयः सन्ति खलु। सत्यं दर्शनं तेन किं ध्यानेन न भवति वा? न दर्शनादीनां विरोधः भवति। विरोधः भवति उपचरितार्थः प्रसज्येरन् नाम तत्र दर्शनशब्दस्य अयमर्थः करणीयः साक्षात् दर्शनम् इति अर्थः न कर्तुं शक्यते खलु। यतोहि भवन्तः वदन्ति ध्यानं नाम अपरोक्षाकारं दर्शनसमाकारम् इति उक्तवन्तः खलु। तत् परमात्मनः साक्षात् दर्शनं तु न भवति। तत्र वस्तुतः मोक्षविषये सामीप्यं सारूप्यं सालोक्यम् इत्यादि इत्यादि अस्ति किल, तत्र सादृश्यम् अस्तु सादृश्यं दर्शनसमानाकारता भवति। तत्तु मोक्षे भवति खलु मोक्षात् पूर्वं। तत्र श्रुतप्रकाशिकायां सुदर्शनव्यासेन उदाहरणमपि दत्तं। वाल्मीकिरामायणतः वृक्षे वृक्षे पश्यामि श्यामलं रघुनन्दनं मारीचः रावणं वदति अदृष्ट्वैव वदति वृक्षे वृक्षे पश्यामि श्यामलं रघुनन्दनं रघुनन्दनं वृक्षे वृक्षे पश्यामि कथं पश्यामि तर्हि भक्ति ध्यानं दर्शनसमानाकारतां गच्छत्येव। न न तत्समीचीनं गच्छति इति अङ्गीकुर्मः परन्तु मोक्षसाधनत्वेन परमात्मनः दर्शनं यदस्ति अपरोक्षज्ञानम् अपरोक्षदर्शनं साक्षात् दर्शनं भवति खलु परमात्मनः तदनन्तरं खलु परमभक्तिर्जागर्ति तदनन्तरं खलु मोक्षः भवति। ध्यानावस्थायामपि तत्र अवस्थायामपि इत्युक्ते तत्र भवत्येव समानाकारत्वं अस्तु तत्र चिन्ता नास्ति दर्शनसमाकारत्वम् अस्तु नाम परन्तु साक्षात् परमात्मनः दर्शनं न भवति वा न वा मोक्षात् पूर्वं। मोक्षात् पूर्वं समानाकारता भवत्येव। समानाकारता न साक्षात् परमात्मनः दर्शनं भवति वा न वा मोक्षात् पूर्वं। न न न साक्षात् अर्चावतारस्य दर्शनः परब्रह्मस्य दर्शनः तत्र अस्माकं तत्र न अर्चावतारस्य इत्यस्य नाम अट्टोत्तर एकशत क्षेत्रेषु भगवान् अर्चारूपेण विराजते। तत् समीचीनं मोक्षे तत्र वैकुण्ठे एवं तत्र क्षीराब्दौ च द्वौ विहाय अन्यत्र सर्वत्र भगवान् अर्चारूपेण विराजते। अर्चारूपं तु साक्षात्कारः भवत्येव अस्माकं सम्प्रदायः तदेव तत् समीचीनं उसमें दर्शन होता है तत् मोक्ष साधनत्वेन अङ्गीकृतं वा मोक्ष साधनत्वेन अङ्गीकृतं वा। तत्र तमिळ् भाषा घाटायामपि आळ्वार् नारायणकण्डे पगल्कण्डे यदा अर्चारूपी तत्र तिरुपतौ गत्वा भगवन्तं यदा वयं पश्यामः साक्षात् समानाकारता भगवतः साक्षात्कारः समानाकारता इति वदामश्चेत् साक्षात्कारः भवति एव साक्षात्कारः भवति एव साक्षात्कारः एव अनुभवः मोक्षस्य उपकारिता का न मोक्षस्य तु उपकारिता वर्तते मोक्षस्य तु उपकारिता अस्माकं स्वरूपस्य तु उद्धारः नास्ति खलु स्वरूपसिद्धिः तदनन्तरं तावत् अस्माकं सायुज्य सालोक्य सामीप्यादि अस्ति वर्तते। अर्चारूपस्य साक्षात्कारः इति यदा उच्यते तत्तु ध्यानपरिपाकेन भवति वा अथवा यथा पश्यतु अहमधुना देहल्याम् अस्मि मम तावत् परश्वः तिरुपतौ तावत् बालाजी दर्शनं भवति इति अधुनैव अहं ध्यानं करोमि भगवतः साक्षात्कारः अधुनापि भवति यथा भगवान् यतोहि तत्र जर्गण्डी जर्गण्डी इति वदन्ति तत् श्रुत्वा तदेव इदं तु वासनासंस्कारजनितमेव खलु ज्ञानं तदेव भो तत्र साक्षात्कारः केषाञ्चित् विदुषां ये तावत् भक्ताः सन्ति तेषां मनसि तादृशसमानाकारता भवत्येव समानाकारता भवति चेत् औपचारिकार्थत्वं स्वीकरणीयं भवति दर्शनश्रुतीनां यत्र श्रुतयः मोक्षसाधनत्वेन दर्शनस्य कारणत्वम् अङ्गीकुर्वन्ति अथवा वदन्ति तत्र शुद्धप्रकाशिककालैः एवमेव तत्र त्रिभिः उदाहरणैः तत्र उक्तं तदहं अस्ति तत् समाधानं नो चेत् भवान् मयैव आगच्छति किल तदानीम् अहं दर्शयिष्यामि चिन्ता आगच्छति वा न वा इति पृष्टवान् आगच्छति किल तदनन्तरं यदा अहं अयमेव सीन् इति किल He is leaving right after the lunch. You want to leave with him or in the evening? No, we have arranged for the evening departure. Whatever it is. Okay.
अंग्रेज चलावा नहीं वही मैं कह रहा हूँ कि समय को देखते हुए पीछे या तो दिन बढ़ाने पड़ेंगे या रात। हाँ। तो आइए अनुभूति के विषय में जो आपने कहा, साक्षात्कार के विषय में, हम अपने सामर्थ्य से तो नहीं कर सकते हैं। यमे वैश्य वृणुते तेन लभ्य तस्य से आत्मा विवृणुते तनुम स्वाम श्रुति से भगवान हमारी जो भावना है उनका सम्मान करते हुए परम कृपा करके और उसका विषय बन सकते हैं। तो स्वप्नादि अनुभूति है ये और किसी के मन के ध्यान का विषय है, वो भगवान उसका अनुसरण कर सकते हैं। तो सर्ववादा नवसरम नानावादानुरोध तत्, तो नानावादानुरोध के रूप में जैसे ब्रह्म सभी वादों का अनुसरण कर सकता है, उसी तरह से जो उपासक है उसकी भावना का भी अनुसरण भगवान करते हैं और उसी तरह से उसकी अनुभूति भी क्यों नहीं हो सकती है। इस तरह से समाधान हमारे यहाँ। इसलिए स्वप्न पदार्थ ही हमारा सत्य है। सत्य है, हमारे में सत्य है, सत्य है। तमेव भांतम अनुभाति सर्वम तस्या भाषा सर्वमिदं विभाति। सर्वमेव विज्ञानम सत्यम। एक बहुत छोटा सा प्रश्न है। तो जब आपने ये कोट करा, आई थिंक न अयम आत्मा प्रवचनेन लभ्यो, राइट? सो जब रामानुजाचार्य जी से वहाँ पे कोट करें अपने रूप से, तब सो वहाँ पे आत्मा शब्द को हम किस तरीके से पढ़ रहे हैं? जीव के तौर पे पढ़ रहे हैं या ब्रह्म के तरीके? जीव के तरीके से। नायम आत्मा प्रवचन, आत्मा शब्द है परमात्मा है। राइट। अच्छा, आत्मा शब्द जो है वो परमात्मा है, जीव नहीं है। जीव नहीं है। अच्छा। अयम परासा। अच्छा। तावत् एवं न लभ्यः। अच्छा, क्योंकि यहाँ पे आगे जाके ही सेज यथा अयम प्रियतमात्मानं प्राप्नोति तथा स्वयमेव भगवान प्रयतते, राइट? हाँ। So then I think he seems to be making a distinction. प्रियतमेव वरणीयो भवति यस्यायं निरतिशयं प्रियः सः एवास्य प्रियतमो भवति यथा अयम। So I think मतलब मुझे अच्छा वो see this is a clarificatory question because in भक्ति हंस आत्मा को सीधा विट्ठलनाथ जी गोसाई जी वो कृष्ण के तौर पे ही देखते हैं। ऐसा मेरा शायद गलत मानना था कि रामानुजाचार्य जी जो हैं वो यथायम करके थोड़ा सा एक डिस्टिंक्शन मेंटेन कर रहे हैं कि जैसे लाइक सॉर्ट ऑफ लाइक लोक में जो प्रियतम को वर्णीय करती है आत्मा, वैसा। तो मे बी इट्स नॉट माय बैड देन। ना ऐसा नहीं, वो आत्मा का मतलब ब्रह्म ही है। ब्रह्म। अच्छा, परमात्मा यहाँ तो ब्रह्म अर्थ है। अच्छा, आत्मा। Thank you for the great discussion. You would like to go right now? Okay. So आगे अब चैतन्य मतानुसारी प्रीति की पंचम पुरुषार्थ रूपता का निरूपण श्री सत्यनारायण दास जी करेंगे। आप जीव इंस्टीट्यूट ऑफ वैदिक स्टडीज़ वृंदावन के संचालक हैं एवं भारतीय व्याकरण, संस्कृत, भक्ति और चैतन्य संप्रदाय के ग्रंथों के ऊपर कोर्सेस डिलीवर करते हैं। मैं आपको प्रस्तुति हेतु आमंत्रित करती हूँ। the slides. Oh, slide, very good. थोड़ा सा आंग्ल भाषा में बोलेंगे क्योंकि